श्रीमद् रामायणे सुन्दरकाण्डे 36 सर्गः। भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितं वाक्यं सीता प्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः। रामनामाङ्गितं चेदं पश्य दिव्यङ्गुलीयकं प्रत्ययार्थं तवानीदं तेन दत्तं महात्मना। समाश्वसिः भद्रं ते क्षीणदुःखपलाह्यसि गृहीत्वा प्रेक्षमाना सा भर्तुः करविभूषणं। भर्तारमिव सम्प्राप्तं जानकी मुदिताभवत्। चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणं। बभूव हर्षोदग्रं च राहुमुक्तैवोडुराट्। चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणं। बभूव हर्षोदग्रं च राहुमुक्तैवोडुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशंस महाकपिं। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम। येनेदं राक्षसपदं त्वयैकेन प्रदर्शितं। शतयोजनविस्तीर्णः सागरो मकरालयः। विक्रमश्लाघनीयेन क्रमता गोष्पतीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभः। यस्य ते नास्ति सन्द्रासो रावणानापि सम्भ्रमः। अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं। यद्यसि प्रेषितस्तेन रामेण विदितात्मना। प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितं। पराक्रमम् अविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या सकुशली रामो धर्मात्मा सत्यसङ्गरः। लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः किं न सागरमेकलां। महीं दहति कोपेन युगान्ताग्निरिवोतितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे। ममैव तु न दुःखानाम् अस्ति मन्ये विपर्ययः। कच्चिन्न विदितो रामः कच्चिन्न परितप्यते। उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनसम्भ्रान्तः कार्येषु च न मुह्यते। कच्चित् पुरुषकार्याणि कुरुते नृपतेः सुतः। द्विविधं त्रिविधोपायम् उपायमपि सेवते। विजिगीषु सुहृत् कच्चित् मित्रेषु च परन्तपः। कच्चिन्मित्राणि लभते मित्रैः चाप्यभिगम्यते। कच्चित् कल्याणमित्रश्च मित्रैः चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः। कच्चित् पुरुषकारं च दैवं च प्रतिपद्यते। कच्चिन्न विगतस्नेहः विवासान्मयि राघवः। कच्चिन्मां व्यसनादस्मात् मोक्षयिष्यति राघवः। सुखानामुचितो नित्यम् अशुकानाम् अनुचितः। दुःखमुत्तरमासाद्य कच्चित् रामो न सीदति। कौसल्यायास्तदा कच्चित् सुमित्रायास्तथैव च। अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च। मन्निमित्तेन मानार्हः कच्चित् शोकेन राघवः। कच्चिन्नान्यमना रामः कच्चिन्मां तारयिष्यति। कच्चित् अक्षौहिणीं भीमां भरतो भ्रातृवत्सलः। त्वजिदीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते। वानराधिपति श्रीमान् सुग्रीव कच्चिदेष्यति
मत्कृते हरिभिर्वीरैः कृतोदन्तनगायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्चरजालेन राक्षसान् विदमिष्यति रौद्रेण कच्चिदस्त्रेण रामेण निहतं रणे रक्ष्याम्यल्पेन कालेन रावणं ससुहृज्जनं कच्चिन्न दत्तेमसमानवर्णं तस्याननं पद्मसमानगन्धि मया विना शुष्यति लोकदीनं जलक्षये पद्ममिवातपेन धर्मापदेशात्यदश्च राज्यं मां चाप्यरण्यं नयतः पदातिं नासीद्यता यस्य न भीर्न शोकः कच्चित् सधैर्यं हृदये करोति न चास्य माता न पिता च नान्यः स्नेहात् विशिष्टोऽस्ति मया समो वा तावद्वकं दूतजिजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रयस्य इतीव देवी वचनं महार्तं तं वानरेन्द्रं मधुराक्तमुत्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम रामा सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् न त्वामिहस्तां जानीते रामः कमललोचनः तेन त्वां नानयत्यासु शशीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमुं प्रकर्षन् महतीं हैरिक्षगणसङ्कुलां विष्टम्भयित्वा बाणौगैः अक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसां तत्र यद्यन्तरा मृत्युः यदि देवाः सहासुराः तास्यन्ति पतिरामस्य सतानपि वदिष्यति तवादर्शनजेनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहादिदैवद्विपः मलयेन च विन्द्येन मेरुणा मन्दरेण च दर्दुरेण च देवी शपे मूलफलेन च दर्दुरेण च देवी शपे मूलफलेन च यथा सुनयनं वल्गु बिम्बोष्टं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरौ शतक्रतुमिवासीनं नागपृष्ठस्य मूर्धनि न मांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नानि पञ्चमं नैव दंशान्नमशकान् न कीडानः सरीसृपान् राघवोपनयेत् गात्रा त्वद्गतेनान्तरात्मना नैव दंशान्नमशकान् न कीडान् न सरीसृपान् राघवोपनयेत् गात्रात् त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यचिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रस्तततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा बलं वा पुष्पं वा यद्वान्यत् सुमनोहरं बहुशोहा प्रियेत्येवं स्वसं त्वाम् अभिभाषते स देवि नित्यं परितप्यमानः त्वामेव सीदेतभिभाषमानः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरण्मुखे साम्बुदशेषचन्द्र निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे
षट्त्रिंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।